गायत्री गीता ओमित्येव सुनामधेयमनघं विश्वात्मनो ब्रह्मणः सर्वेष्वेव हि तस्य नाम सुवसोरेतत्प्रधानं मतं यं वेदा निगदन्ति न्यायनिरतं श्रीसच्चिदानन्दकम् लोके समदर्शिनं नियमनं चाकारहीनं प्रभुं भूर्वै प्राण इति ब्रुवन्तु मुनयो वेदान्तपारं गताः प्राणः सर्वविचेतनेषु प्रसृतः सामान्यरूपेण च एतेनैव विसिध्यते हि सकलं नूनं समानं जगत् दृष्टव्यः सकलेषु जन्तुषु जनैर्नित्यं ह्यसुश्चात्मवत् भुवरनाशो लोके सकलविपदां वै निगदितः कृतं कार्यं कर्तव्यमिति मनसा चास्य करणं फलासम्मर्त्या ये विदधति न वै कर्मनिरताः लभन्ते नित्यं ते जगति प्रसादं सुमनसां स्वरेशो वै शब्दो निगदति मनः स्थैर्यकरणं तथा सौख्यं स्वास्थ्यं ह्युपदिशति चित्तस्य चलतः निमग्नत्वं सत्यव्रतसरसि चक्षति उत त्रिधां शान्तिं हेतां भुवि च लभते संयमरतः ततो वै निष्पत्तिः स भुवि मतिमान् पण्डितवरः विजानन् गुह्यं यो मरणजीवनस्यो तदखिलम् अनन्ते संसारे विचरति भयासक्तिरहितः तथा निर्माणं वै निजगतिविधीनां प्रकुरुते सवितुस्तु पदं वितनोति ध्रुवं मनुजो बलवान् सवितेव भवेत् विषया अनुभूतिपरिस्थितयस्तु सदात्मन एव गणेदिति सः वरेण्यं चैतद्वै प्रकटयति श्रेष्ठत्वमनिशम् सदा पश्येत् श्रेष्ठं मननपि श्रेष्ठस्य विदधेत् तथा लोके श्रेष्ठं सरलमनसा कर्म च भजेत् तदित्थं श्रेष्ठत्वं व्रजति मनुजः शोभितगुणैः भर्गो व्याहरते पदं हि नितरां लोकः सुलोको भवेत् पापे पापविनाशने त्वविरतं दत्तावधानो वसेत् दृष्ट्वा दुष्कृतिदुर्विपाकनिचयं तेभ्यो जुगुप्सेद्धि च तन्नाशय विधीयतां च सततं संघर्षमेभिः सह देवस्येति तु व्याकरोत्यमरतां मर्त्योऽपि सम्प्राप्यते देवानामिव शुद्धदृष्टिकरणात् सेवोपचाराद्भुवि निःस्वार्थं परमार्थकर्मकरणात् दीनाय दानात् तथा बाह्याभ्यन्तरमस्य देवभुवनं संसृज्यते चैव हि धीमहि सर्वविधं शुचिमेव शक्तिचयवयमितुपदिष्टाः नो मनुजे लभते सुखशान्ति मनेन विनेति वदन्ति हि वेदाः धियो मत्योन्मथ्यागमनिगममन्त्रान् सुमतिमान् विजानीयातत्त्वं विमलनवनीतं परमिव यतोऽस्मिन् लोके वै संशयगतविचारस्थलसते मतिः शुद्धैवाञ्छा प्रकटयति सत्यं सुमनसे यो नो वास्ति तु शक्तिसाधनचयो न्यूनाधिकश्चाथवा भागं न्यूनतमं हि तस्य विदधे महात्मा प्रसादाय च
यत्पश्चादवशिष्टभागमखिलं त्यक्त्वा फलासंहृदि तद्धीनेष्वभिलाषवत्सु वितरेत् ये शक्तिहीनाः स्वयं। प्रचोदयात् स्वं त्वितरांश्च मानवान् नरः प्रयाणाय च सत्यवर्तमनि कृतं हि कर्माखिलमित्थमङ्गिना वदन्ति धर्मम् इति हि विपश्चितः। गायत्री गीतां ह्येतां यो नरो वेत्ति तत्त्वतः समुक्त्वा सर्वदुःखेभ्यः सदानन्दे निमज्जति। ओमित्येव सुनामधेयमनघं विश्वात्मनो ब्रह्मणः सर्वेष्वेव हि तस्य नाम सुवसोरेतत्प्रधानं मतं यं वेदा निगदन्ति न्यायनिरतं श्रीसच्चिदानन्दकं लोके समदर्शिनं नियमनं चाकारहीनं प्रभुं। भूर्वै प्राण इति ब्रुवन्तु मुनयो वेदान्तपारं गताः प्राणः सर्वविचेतनेषु प्रसृतः सामान्यरूपेण च एतेनैव विसिध्यते हि सकलं नूनं समानं जगत् दृष्टव्यः सकलेषु जन्तुषु जनैर्नित्यं ह्यसुश्चात्मवत्। भुवरनाशो लोके सकलविपदां वै निगदितः कृतं कार्यं कर्तव्यमिति मनसा चास्य करणं फलासम्मर्त्या ये विदधति न वै कर्मनिरताः लभन्ते नित्यं ते जगति प्रसादं सुमनसां। स्वरेशो वै शब्दो निगदति मनः स्थैर्यकरणं तथा सौख्यं स्वास्थ्यं ह्युपदिशति चित्तस्य चलतः। निमग्नत्वं सत्यव्रतसरसि चाचक्षति उत त्रिधां शान्तिं हेतां भुवि च लभते संयमरतः। ततो वै निष्पत्तिः स भुवि मतिमान् पण्डितवरः विजानन् गुह्यं यो मरण जीवनस्यो तदखिलम् अनन्ते संसारे विचरति भयासक्तिरहितस् तथा निर्माणं वै निजगतिविधीनां प्रकुरुते। सवितुस्तु पदं वितनोति ध्रुवं मनुजो बलवान् सवितेव भवेत् विषया अनुभूति परिस्थितयस्तु सदात्मन एव गणेदिति सः। वरेण्यञ्चैतद्वै प्रकटयति श्रेष्ठत्वमनिशं सदा पश्येच्छ्रेष्ठं मननपि श्रेष्ठस्य विदधेत्। तथा लोके श्रेष्ठं सरलमनसा कर्म च भजेत् तदित्थं श्रेष्ठत्वं व्रजति मनुजः शोभितगुणैः। भर्गो व्याहरते पदं हि नितरां लोकः सुलोको भवेत्। पापे पापविनाशने त्वविरतं दत्तावधानो वसेत्। दृष्ट्वा दुष्कृतिदुर्विपाकनिचयं तेभ्यो जुगुप्सेद्धि च तन्नाशय विधीयतां च सततं संघर्षमेभिः सह। देवस्येति तु व्याकरोत्यमरतां मर्त्योऽपि सम्प्राप्यते। देवानामिव शुद्धदृष्टिकरणात् सेवोपचाराद्भुवि निःस्वार्थं परमार्थकर्मकरणात् दीनाय दानत्तथा। बाह्याभ्यन्तरमस्य देवभुवनं संसृज्यते चैव हि धीमहि सर्वविधं शुचिमेव शक्ति च वयमितुपदिष्टाः। नो मनुजे लभते सुखशान्ति मनेन विनेति वदन्ति हि वेदाः।
धियो मत्योन्मत्यागमनिगममन्त्रान् सुमतिमान् विजानीयातत्त्वं विमलनवनीतं परमिव। यतोऽस्मिन् लोके वै संशयगतविचारस्थलसते मतिः शुद्धैवाञ्छा प्रकटयति सत्यं सुमनसे। यो नो वास्ति तु शक्तिसाधनचयो न्यूनाधिकश्चाथवा भागं न्यूनतमं हि तस्य विदधे महात्मा प्रसादाय च। यत्पश्चादवशिष्टभागमखिलं त्यक्त्वा फलासंहृदि तद्धीनेष्वभिलाषवत्सु वितरेत् ये शक्तिहीनाः स्वयं। प्रचोदयात् स्वं त्वितरांश्च मानवान् नरः प्रयाणाय च सत्यवर्तमनि। कृतं हि कर्माखिलमित्थमङ्गिना वदन्ति धर्मम् इति हि विपश्चितः। गायत्री गीतां ह्येतां यो नरो वेत्ति तत्त्वतः समुक्त्वा सर्वदुःखेभ्यः सदानन्दे निमज्जति। ओमित्येव सुनामधेयमनघं विश्वात्मनो ब्रह्मणः सर्वेष्वेव हि तस्य नाम सुवसोरेतत्प्रधानं मतं। यं वेदा निगदन्ति न्यायनिरतं श्रीसच्चिदानन्दकं लोके समदर्शिनं नियमनं चाकारहीनं प्रभुं। भूर्वै प्राण इति ब्रुवन्तु मुनयो वेदान्तपारं गताः। प्राणः सर्वविचेतनेषु प्रसृतः सामान्यरूपेण च। एतेनैव विसिध्यते हि सकलं नूनं समानं जगत्। दृष्टव्यः सकलेषु जन्तुषु जनैर्नित्यं ह्यसुश्चात्मवत्। भुवरनाशो लोके सकलविपदां वै निगदितः। कृतं कार्यं कर्तव्यमिति मनसा चास्य करणं। फलासम्मर्त्या ये विदधति न वै कर्मनिरताः लभन्ते नित्यं ते जगति हि प्रसादं सुमनसां। स्वरेशो वै शब्दो निगदति मनः स्थैर्यकरणं। तथा सौख्यं स्वास्थ्यं ह्युपदिशति चित्तस्य चलतः। निमग्नत्वं सत्यव्रतसरसि चक्षति उत त्रिधां शान्तिं हेतां भुवि च लभते संयमरतः। ततो वै निष्पत्तिः स भुवि मतिमान् पण्डितवरः। विजानन् गुह्यं यो मरणजीवनस्यो तदखिलम्। अनन्ते संसारे विचरति भयासक्तिरहितस्। तथा निर्माणं वै निजगतिविधीनां प्रकुरुते। सवितुस्तु पदं वितनोति ध्रुवं मनुजो बलवान् सवितेव भवेत्। विषया अनुभूतिपरिस्थितयस्तु सदात्मन एव गणेदिति सः। वरेण्यञ्चैतद्वै प्रकटयति श्रेष्ठत्वमनिशम्। सदा पश्येच्छ्रेष्ठं मननपि श्रेष्ठस्य विदधेत्। तथा लोके श्रेष्ठं सरलमनसा कर्म च भजेत्। तदित्थं श्रेष्ठत्वं व्रजति मनुजः शोभितगुणैः। भर्गो व्याहरते पदं हि नितरां लोकः सुलोको भवेत्। पापे पापविनाशने त्वविरतं दत्तावधानो वसेत्। दृष्ट्वा दुष्कृतिदुर्विपाकनिचयं तेभ्यो जुगुप्सेद्धि च। तन्नाशय विधीयतां च सततं संघर्षमेभिः सह। देवस्येति तु व्याकरोत्यमरतां
मर्त्योऽपि सम्प्राप्यते। देवानामिव शुद्धदृष्टिकरणात् सेवोपचाराद्भुवि निःस्वार्थं परमार्थकर्मकरणात् दीनाय दानात्तथा बाह्याभ्यन्तरमस्य देवभुवनं संसृज्यते चैव हि धीमहि सर्वविधं शुचिमेव शक्तिचयवयमितुपदिष्टाः नो मनुजे लभते सुखशान्ति मनेन विनेति वदन्ति हि वेदाः। धियो मत्योन्मथ्यागमनिगममन्त्रान् सुमतिमान् विजानीयातत्त्वं विमलनवनीतं परमिव। यतोऽस्मिन् लोके वै संशयगतविचारस्थलसते मतिः शुद्धैवाञ्छा प्रकटयति सत्यं सुमनसे। यो नो वास्ति तु शक्तिसाधनचयो न्यूनाधिकश्चाथवा भागं न्यूनतमं हि तस्य विदधे महात्मा प्रसादाय च। यत्पश्चादवशिष्टभागमखिलं त्यक्त्वा फलासंहृदि तद्धीनेष्वभिलाषवत्सु वितरेत् ये शक्तिहीनाः स्वयं। प्रचोदयात् स्वं त्वितरांश्च मानवान् नरः प्रयाणाय च सत्यवर्तमनि। कृतं हि कर्माखिलमित्थमङ्गिना वदन्ति धर्मम् इति हि विपश्चितः। गायत्री गीतां ह्येतां यो नरो वेत्ति तत्त्वतः समुक्त्वा सर्वदुःखेभ्यः सदानन्दे निमज्जति। ओमित्येव सुनामधेयमनघं विश्वात्मनो ब्रह्मणः सर्वेष्वेव हि तस्य नाम सुवसोरेतत्प्रधानं मतं। यं वेदा निगदन्ति न्यायनिरतं श्रीसच्चिदानन्दकं लोके समदर्शिनं नियमनं चाकारहीनं प्रभुं। भूर्वै प्राण इति ब्रुवन्तु मुनयो वेदान्तपारं गताः। प्राणः सर्वविचेतनेषु प्रसृतः सामान्यरूपेण च। एतेनैव विसिध्यते हि सकलं नूनं समानं जगत्। दृष्टव्यः सकलेषु जन्तुषु जनैर्नित्यं ह्यसुश्चात्मवत्। भुवरनाशो लोके सकलविपदां वै निगदितः। कृतं कार्यं कर्तव्यमिति मनसा चास्य करणं। फलासम्मर्त्याये विदधति न वै कर्मनिरताः लभन्ते नित्यं ते जगति हि प्रसादं सुमनसां। स्वरेशो वै शब्दो निगदति मनः स्थैर्यकरणं। तथा सौख्यं स्वास्थ्यं ह्युपदिशति चित्तस्य चलतः। निमग्नत्वं सत्यव्रतसरसि चक्षति उत त्रिधां शान्तिं हेतां भुवि च लभते संयमरतः। ततो वै निष्पत्तिः स भुवि मतिमान् पण्डितवरः। विजानन् गुह्यं यो मरण जीवनस्यो तदखिलम्। अनन्ते संसारे विचरति भयासक्तिरहितस्। तथा निर्माणं वै निजगतिविधीनां प्रकुरुते। सवितुस्तु पदं वितनोति ध्रुवं मनुजो बलवान् सवितेव भवेत्। विषया अनुभूतिपरिस्थितयस्तु सदात्मन एव गणेदिति सः। वरेण्यञ्चैतद्वै प्रकटयति श्रेष्ठत्वमनिशम्। सदा पश्येच्छ्रेष्ठं मननपि श्रेष्ठस्य विदधेत्। तथा लोके श्रेष्ठं सरलमनसा कर्म च भजेत्।
तदित्थं श्रेष्ठत्वं व्रजति मनुजः शोभितगुणैः भर्गो व्याहरते पदं हि नितरां लोकः सुलोको भवेत् पापे पापविनाशने त्वविरतं दत्तावधानो वसेत् दृष्ट्वा दुष्कृतिदुर्विपाकनिचयं तेभ्यो जुगुप्सेद्धि च तन्नाशय विधीयतां च सततं संघर्षमेभिः सह देवस्येति तु व्याकरोत्यमरतां मर्त्योऽपि सम्प्राप्यते देवानामिव शुद्धदृष्टिकरणात् सेवोपचाराद्भुवि निःस्वार्थं परमार्थकर्मकरणात् दीनाय दानात्तथा बाह्याभ्यन्तरमस्य देवभुवनं संसृज्यते चैव हि धीमहि सर्वविधं शुचिमेव शक्तिचयवयमितुपदिष्टाः नो मनुजे लभते सुखशान्ति मनेन विनेति वदन्ति हि वेदाः धियो मत्योन्मथ्यागमनिगममन्त्रान् सुमतिमान् विजानीयातत्त्वं विमलनवनीतं परमिव यतोऽस्मिन् लोके वै संशयगतविचारस्थलसते मतिः शुद्धैवाञ्छा प्रकटयति सत्यं सुमनसे यो नो वास्ति तु शक्तिसाधनचयो न्यूनाधिकश्चाथवा भागं न्यूनतमं हि तस्य विदधे महात्मा प्रसादाय च यत्पश्चादवशिष्टभागमखिलं त्यक्त्वा फलासंहृदि तद्धीनेष्वभिलाषवत्सु वितरेत् ये शक्तिहीनाः स्वयं प्रचोदयात् स्वं त्वितरांश्च मानवान् नरः प्रयाणाय च सत्यवर्तमनि कृतं हि कर्माखिलमित्थमङ्गिना वदन्ति धर्मम् इति हि विपश्चितः गायत्री गीतां ह्येतां यो नरो वेत्ति तत्त्वतः समुक्त्वा सर्वदुःखेभ्यः सदानन्दे निमज्जति ओमित्येव सुनामधेयमनघं विश्वात्मनो ब्रह्मणः सर्वे स्वेव हि तस्य नाम सुवसोरेतत्प्रधानं मतं यं वेदा निगदन्ति न्यायनिरतं श्रीसच्चिदानन्दकं लोके समदर्शिनं नियमनं चाकारहीनं प्रभुं भूर्वै प्राण इति ब्रुवन्तु मुनयो वेदान्तपारं गताः प्राणः सर्वविचेतनेषु प्रसृतः सामान्यरूपेण च एतेनैव विसिध्यते हि सकलं नूनं समानं जगत् दृष्टव्यः सकलेषु जन्तुषु जनैर्नित्यं ह्यसुश्चात्मवत् भुवरनाशो लोके सकलविपदां वै निगदितः कृतं कार्यं कर्तव्यमिति मनसा चास्य करणं फलासम्मर्त्याये विदधति न वै कर्मनिरताः लभन्ते नित्यं ते जगति प्रसादं सुमनसां स्वरेशो वै शब्दो निगदति मनः स्थैर्यकरणं तथा सौख्यं स्वास्थ्यं ह्युपदिशति चित्तस्य चलतः निमग्नत्वं सत्यव्रतसरसि चाचक्षति उत त्रिधां शान्तिं हेतां भुवि च लभते संयमरतः ततो वै निष्पत्तिः स भुवि मतिमान् पण्डितवरः विजानन् गुह्यं यो मरण जीवनस्यो तदखिलं
अनन्ते संसारे विचरति भयासक्तिरहितस्तथा निर्माणं वै निजगतिविधीनां प्रकुरुते। सवितुस्तु पदं वितनोति ध्रुवं मनुजो बलवान् सवितेव भवेत्। विषया अनुभूति परिस्थितयस्तु सदात्मन एव गणेदिति सः। वरेण्यञ्चैतद्वै प्रकटयति श्रेष्ठत्वमनिशं सदा पश्येत् श्रेष्ठं मननपि श्रेष्ठस्य विदधेत्। तथा लोके श्रेष्ठं सरलमनसा कर्म च भजेत् तदित्थं श्रेष्ठत्वं व्रजति मनुजः शोभितगुणैः। भर्गो व्याहरते पदं हि नितरां लोकः सुलोको भवेत्। पापे पापविनाशने त्वविरतं दत्तावधानो वसेत्। दृष्ट्वा दुष्कृतिदुर्विपाकनिचयं तेभ्यो जुगुप्सेद्धि च तन्नाशय विधीयतां च सततं संघर्षमेभिः सह। देवस्येति तु व्याकरोत्यमरतां मर्त्योऽपि सम्प्राप्यते। देवानामिव शुद्धदृष्टिकरणात् सेवोपचाराद्भुवि निःस्वार्थं परमार्थकर्मकरणात् दीनाय दानात्तथा। बाह्याभ्यन्तरमस्य देवभुवनं संसृज्यते चैव हि। धीमहि सर्वविधं शुचिमेव शक्तिचयवयमितुपदिष्टाः। नो मनुजे लभते सुखशान्ति मनेन विनेति वदन्ति हि वेदाः। धियो मत्योन्मत्यागमनिगममन्त्रान् सुमतिमान् विजानीयातत्त्वं विमलनवनीतं परमिव। यतोऽस्मिन् लोके वै संशयगतविचारस्थलसते मतिः शुद्धैवाञ्छा प्रकटयति सत्यं सुमनसे। यो नो वास्ति तु शक्तिसाधनचयो न्यूनाधिकश्चाथवा भागं न्यूनतमं हि तस्य विदधे महात्मा प्रसादाय च। यत्पश्चादवशिष्टभागमखिलं त्यक्त्वा फलासंहृदि तद्धीनेष्वभिलाषवत्सु वितरेत् ये शक्तिहीनाः स्वयं। प्रचोदयात् स्वं त्वितरांश्च मानवान् नरः प्रयाणाय च सत्यवर्तमनि। कृतं हि कर्माखिलमित्थमङ्गिना वदन्ति धर्मम् इति हि विपश्चितः। गायत्री गीतां ह्येतां यो नरो वेत्ति तत्त्वतः समुक्त्वा सर्वदुःखेभ्यः सदानन्दे निमज्जति। ओमित्येव सुनामधेयमनघं विश्वात्मनो ब्रह्मणः सर्वेष्वेव हि तस्य नाम सुवसोरेतत्प्रधानं मतं। यं वेदा निगदन्ति न्यायनिरतं श्रीसच्चिदानन्दकं लोके समदर्शिनं नियमनं चाकारहीनं प्रभुं। भूर्वै प्राण इति ब्रुवन्तु मुनयो वेदान्तपारं गताः। प्राणः सर्वविचेतनेषु प्रसृतः सामान्यरूपेण च। एतेनैव विसिध्यते हि सकलं नूनं समानं जगत्। दृष्टव्यः सकलेषु जन्तुषु जनैर्नित्यं ह्यसुश्चात्मवत्। भुवरनाशो लोके सकलविपदां वै निगदितः। कृतं कार्यं कर्तव्यमिति मनसा चास्य करणं। फलासम्मर्त्या ये विदधति न वै कर्मनिरताः
लभन्ते नित्यं ते जगति प्रसादं सुमनसाम् स्वरेशो वै शब्दो निगदति मनः स्थैर्यकरणं तथा सौख्यं स्वास्थ्यं ह्युपदिशति चित्तस्य चलतः निमग्नत्वं सत्यव्रतसरसि चक्षति उत त्रिधां शान्तिं हेतां भुवि च लभते संयमरतः ततो वै निष्पत्तिः स भुवि मतिमान् पण्डितवरः विजानन् गुह्यं यो मरणजीवनस्योतदखिलम् अनन्ते संसारे विचरति भयासक्तिरहितस्तथा निर्माणं वै निजगतिविधीनां प्रकुरुते सवितुस्तु पदं वितनोति ध्रुवं मनुजो बलवान् सवितेव भवेत् विषया अनुभूतिपरिस्थितयस्तु सदात्मन एव गणेदिति सः वरेण्यञ्चैतद्वै प्रकटयति श्रेष्ठत्वमनिशं सदा पश्येत् श्रेष्ठं मननपि श्रेष्ठस्य विदधेत् तथा लोके श्रेष्ठं सरलमनसा कर्म च भजेत् तदित्थं श्रेष्ठत्वं व्रजति मनुजः शोभितगुणैः भर्गो व्याहरते पदं हि नितरां लोकः सुलोको भवेत् पापे पापविनाशने त्वविरतं दत्तावधानो वसेत् दृष्ट्वा दुष्कृतिदुर्विपाकनिचयं तेभ्यो जुगुप्सेद्धि च तन्नाशय विधीयतां च सततं संघर्षमेभिः सह देवस्येति तु व्याकरोत्यमरतां मर्त्योऽपि सम्प्राप्यते देवानामिव शुद्धदृष्टिकरणात् सेवोपचाराद्भुवि निःस्वार्थं परमार्थकर्मकरणात् दीनाय दानात् तथा बाह्याभ्यन्तरमस्य देवभुवनं संसृज्यते चैव हि धीमहि सर्वविधं शुचिमेव शक्तिचयवयमितुपदिष्टाः नो मनुजे लभते सुखशान्ति मनेन विनेति वदन्ति हि वेदाः धियो मत्योन्मत्यागमनिगममन्त्रान् सुमतिमान् विजानीयातत्त्वं विमलनवनीतं परमिव यतोऽस्मिन् लोके वै संशयगतविचारस्थलसते मतिः शुद्धैवाञ्छा प्रकटयति सत्यं सुमनसे यो नो वास्ति तु शक्तिसाधनचयो न्यूनाधिकश्चाथवा भागं न्यूनतमं हि तस्य विदधे महात्मा प्रसादाय च यत्पश्चादवशिष्टभागमखिलं त्यक्त्वा फलासंहृदि तद्धीनेष्वभिलाषवत्सु वितरेत् ये शक्तिहीनाः स्वयं प्रचोदयात् स्वं त्वितरांश्च मानवान् नरः प्रयाणाय च सत्यवर्तमनि कृतं हि कर्माखिलमित्थमङ्गिना वदन्ति धर्मम् इति हि विपश्चितः गायत्री गीतां हेतां यो नरो वेत्ति तत्त्वतः समुक्त्वा सर्वदुःखेभ्यः सदानन्दे निमज्जति। तो प्रिय दर्शकों, गायत्री गीता का पाठ करने से सभी प्रकार के संकटों का नाश होता है। आप पाठ अवश्य श्रवण करें और चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को अवश्य दबाएं। जय श्री राम।